ये केपी उपस्थिता सन्ति तेषां कृते नमस्कारः। ये उपस्थिता सन्ति एकवारं किञ्चित् स्पष्टतां कुर्वन्तु, भवन्तः ध्वनि सम्यक् रूपेण श्रोतुं शक्नुवन्ति अथवा न इति, तदनु अग्रे वयं चर्चां कुर्मः। अद्य अस्माकं यः विषयवस्तु अस्ति तद् भवति नलचम्पुः। नलचम्पुः तु वयं जानीमः एव, नलचम्पुः भवति त्रिविक्रमभट्टस्य एव कृति, अतः प्रायः इदानीम् अहमपि अत्र द्रष्टुं शक्नोमि ये चत्वारः पञ्चजनाः एव अत्र सक्रियाः सन्ति। ते स्वकीयं मतम् अत्र स्थापयन्तु, भवन्तः ध्वनिं श्रोतुं शक्नुवन्ति अथवा न इति। अस्तु अस्तु, सम्यक्। संस्कृतसाहित्य इतिहासे यदि वयं पश्यामः, तत्र नाम साहित्यक्षेत्रे बहूनां कवीनां बहवः कृतयः सन्ति एव, तत्र संशयः एव नास्ति। यथा आरम्भं पश्यामः चेत् तत्र भासतः आरभ्य एव इदानीं पर्यन्तं बहवः कवयः सन्ति एव। तेषु किं भवति, गद्यात्मकरचना बहूनां भवति, पद्यात्मकरचना बहूनां भवति, किन्तु गद्यपद्यात्मकरचना बहु न्यूनां कवीनां भवति। तेषु एकः भवति त्रिविक्रमभट्टः। भट्टस्य भवन्तः नलचम्पु प्रसिद्धा कृतिः एव अस्ति। इदानीं त्रिविक्रमभट्टस्य एव नलचम्पु विषये वयं चर्चां कुर्मः। ये खलु प्रश्नाः अत्रापि आगमिष्यन्ति, अस्माकम् आर् एस् टि भवतु, टि जि टि भवतु, पि जि टि भवतु, सि टेट् परीक्षा भवतु, तेषु परीक्षासु अपि ये नाम किं तद् गुरुत्वपूर्णप्रश्नाः सन्ति, तानपि अत्र वयं चर्चां कुर्मः एव। ततः पूर्वं ये केऽपि अत्र नूतनाः सन्ति तेषां कृते एव निवेदनमस्ति, चेनल् सब्स्क्रैब् आदिकं कुर्वन्तु। द्वितीयं, भवन्तः नियुक्तिसम्पर्के सूचनां प्राप्तुं भवन्तः इन्स्टाग्राम् मध्ये अपि प्रविष्टुं शक्नुवन्ति एव। पुनश्च भवन्तः अपि टेलिग्राम्तः अपि त्रिविक्रमभट्टस्य यत् कृतिः अस्ति नलचम्पु, तस्य एव सारांशं भवन्तः इतः प्राप्तुमपि शक्नुवन्ति एव। भवन्तः अवगच्छन्ति एव अत्र सम्पूर्णं निःशुल्क एव भवन्तः वीडियो आदिकं प्राप्तुम् अर्हन्ति, पी डि एफ़् आदिकं मे भवन्तः निःशुल्केन प्राप्तुम् अर्हन्ति। अस्तु, आरम्भं कुर्मः। प्रारम्भिकसमये त्रिविक्रमभट्टस्य संक्षिप्त जीवनचरित्रं पुनश्च तस्य कृतीनां विषये संक्षिप्तरूपेण जानीमः एव। प्रथमप्रश्नः अस्ति, नलचम्पुकाव्यस्य नलचम्पुकाव्यस्य पुनश्च मदालसचम्पुकाव्यस्य रचयिता अस्ति त्रिविक्रमभट्टः एव। एतद् भवन्तः अवगच्छन्तु, त्रिविक्रमभट्टस्य कृतिद्वयमस्ति। प्रथमकृति किम् अस्ति, नलचम्पु। द्वितीय अपर एका अपि कृतिः अस्ति, यस्य नाम भवति मदालसचम्पु इति। अर्थात् चम्पूकाव्यस्य एव सम्पूर्णमेव सः किं भवति, प्रारम्भिककाव्यम् इति वक्तुमपि शक्नुमः एव। काव्यविषये अपि स्पष्टतां भवताम् अस्ति इति चिन्तयामि, यथा काव्यं द्विविधम् अस्ति, श्रव्यं दृश्यम् इति। दृश्यं मध्ये भवन्तः नाटकादि भवन्ति, श्रव्यमपि तत्रापि त्रिविधम् आगच्छति, यथा गद्यं पद्यं चम्पू इति। गद्य अपि द्विविधं भवति, एका अस्ति अत्र आख्यायिका, अपरम् एका भवति गद्य। अपि अस्माकं भागद्वयं भवति, पुनश्च तत्र चम्पु अपि किं भागत्रयम् अस्ति, गद्यं पद्यं चम्पु इति। गद्यपद्यविषये अनन्तरं चर्चां कुर्मः, किन्तु चम्पु मध्ये एव किम् एकः एव कविः भवति, प्रसिद्धः अस्ति, अतः तस्य नाम किं भवति, त्रिविक्रमभट्टः भवति। तस्य कृतिद्वयम् अस्ति, एकमस्ति नलचम्पु, अपरम् अस्ति मदालसचम्पु इति। त्रिविक्रमभट्टस्य अपरे अपि एका नाम अस्ति, तद्भवति सिंहादित्य इति। स सिंहादित्यनाम्नापि किं भवति, प्रसिद्धमपि भवति एव। तस्य उपलब्धेषु चम्पूकाव्येषु चम्पूकाव्यं स्य नाम भवति नलचम्पु इति। इतोपि तत्र अपर एकापि नाम भवति, यतोहि तत्र किम् अस्ति, नलचम्पूकाव्ये वयं नल दमयन्ति एतयोः वार्तालापं वयं शृणुमः। यत्र भवन्तः एतत् नामस्मरणं स्थापयन्तु, दमयन्ति कथा इति तस्य काव्यस्य अपरापि नाम अस्ति नलचम्पूकाव्ये। वयं किं पश्यामः एव, तत् नल पुनश्च दमयन्ति एतयोः कथां वयं यत्र यतोहि तत्र शृणुमः, अतः तस्य अपरनाम भवति दमयन्ति कथा इति। साहित्यिकदृष्ट्या प्रथमं महत्त्वपूर्णमपि साहित्यं भवति, चम्पूकाव्यक्षेत्रे अपि प्रथमं चम्पूकाव्यं भवति। अतः एतावत् ज्ञातवन्तः एव, चम्पूकाव्ये पुनश्च मदलसकाव्यस्य एव सः रचयिता भवति त्रिविक्रमभट्टः। त्रिविक्रमभट्टस्य अपरनाम अस्ति सिंहादित्यः। तस्य प्रथम एव कृतिः अस्ति नलचम्पु। नलचम्पु इति काव्यस्य अपि अन्य एकं नाम अस्ति भवति दमयन्ति कथा। त्रिविक्रमभट्टस्य यद् कथा भवन्ति तद् ते विषयः किं भवति, किञ्चित् प्रौढकविः अस्ति। प्रौढकविः इत्युक्ते तस्य रचना किञ्चित् उत्कृष्टा अस्ति, तत्र ये शब्दाः अपि प्रयुक्ताः भवन्ति ते शब्दाः अपि किञ्चित् उत्कृष्टाः शब्दाः सन्ति।
यथा इदानीम् अहम् अत्र संस्कृतं वदामि, अत्यन्तं सरलं संस्कृतं वदामि, किन्तु कालिदासस्य यदि अभिज्ञानशाकुन्तलं भवन्तः पश्यन्ति तत्र अत्यन्तं कष्टं संस्कृतं भवति। यथा उत्कले भवन्तः पश्यन्ति, उत्कले संस्कृतं शृण्वन्ति, उत्कलस्य संस्कृतम् अत्यन्तं सरलं भवति, किन्तु भवन्तः यदि गच्छन्ति कुत्र उत्तरप्रदेशं गच्छन्ति तत्र ये विद्वांसः सन्ति तेषां संस्कृतम् अत्यन्तं कष्टं भवति, तदेव भवति प्रौढगवि इति। तत्र तस्य किं रचना अत्यन्तं कष्टयुक्तम् अस्ति एव। अस्तु, तस्य संक्षिप्तपरिचयम् इदानीं जानीमः एव। तस्य जन्मविषये कदाचित् प्रश्नः आगच्छति, अतः किञ्चित् एतेषु विषयेषु अपि सामान्यज्ञानं भवेत् एव। तस्य जन्मविषये यद्यपि सम्यक् रूपेण किं न लभ्यते, सम्यक् रूपेण अपि यद्यपि तस्य जन्मवृत्तान्तविषये यद्यपि बहूनां भिन्नं भिन्नं मतं भवति, तथापि बहूनां मतम् अस्ति तस्य जन्म भवति दशमशताब्दी इति। स संस्कृतसाहित्यक्षेत्रे सभङ्गश्लेषाश्लेष्य चम्पूकाव्यस्य एव लेखनं करोति। चम्पूकाव्यक्षेत्रे तस्य एव तस्य कृतिः भवति संस्कृतसाहित्यक्षेत्रे, यथा सभङ्गश्लेष इत्यादि नाम श्लेष अलङ्कारस्य, सभङ्गश्लेष अलङ्कारस्य प्रयोगं कृत्वा चम्पूकाव्यस्य लेखनं करोति। चम्पूकाव्यमे तस्य विषयः अस्ति, तस्य प्रमुखकृतिद्वयं भवति, एकमस्ति नलचम्पू, अपरमेकमस्ति मदालसचम्पू इति। नमस्ते दीप्तिरेखा भगिनी, भवत्याः सन्देशं मम अत्र पठामि। मोक् टेस्ट् आनन्तु, निश्चयेन अग्रे मोक् टेस्ट् आगमिष्यति, यथा आर् एस् टि अस्माकं परीक्षा अस्ति, ततः पूर्वम् एकमासात्मक एकं सत्रं भविष्यति, तत्र मुख्यतः चत्वारः मोक् टेस्ट् भविष्यति, एकमासं कण्टिन्यू अपि निरन्तरमपि कक्षा तत्र भविष्यति परीक्षा पर्यन्तम्। इत्युक्ते एकमासात्मक इदानीं योजना चलति, शीघ्रं तदा आगमिष्यति, तत्र भवन्तः मोक् टेस्ट् आदिकं सर्वं प्राप्स्यन्ति एव। सम्पूर्ण 150 अङ्कानामेव मोक् टेस्ट् तद् भविष्यति एव। अस्तु, अग्रे इदानीं पश्यामः त्रिविक्रमभट्टस्य संक्षिप्तपरिचयविषये वा। त्रिविक्रमस्य यदि जन्म यदि वयं पश्यामः, कदाचित् प्रश्नोपि आगच्छति त्रिविक्रमभट्टस्य कस्मिन् गोत्रे जन्म अभवत् इति, तत्र उत्तरं किं भवति, त्रिविक्रमभट्टस्य जन्म भवति साण्डिल्यगोत्रीय सः आसीत्। एतदपि किं मनसि वयं स्थापयामः, त्रिविक्रमभट्टस्य जन्म कस्मिन् गोत्रे अभवत् इत्युक्ते तत्र साण्डिल्यगोत्रे अभवत् एव। किञ्चित् एतेषु विषयेषु चर्चां न कुर्मः, यथा अत्र भवन्तः पृच्छन्ति परीक्षा इत्यादि विषये, मोक् टेस्ट् विषये, एतेषु विषये अनन्तरं चर्चां कुर्मः सत्रात् अनन्तरं। परीक्षा कदा भविष्यति तदा सूचना आगच्छति, इदानीं केवलं विषयं वयं पठामः, अन्तिमे तस्य तेषु विषयेषु चर्चां कुर्मः एव। यदि अत्र किमपि सन्देहः भवति तदा अत्र पृच्छन्तु। कर्मनिष्ठब्राह्मणस्य गृहे अभवत् एव, त्रिविक्रमभट्टस्य पितुः नाम अत्र लिखितमस्ति, तत् नाम कदाचित् प्रश्नः भविष्यति, त्रिविक्रमभट्टस्य गोत्रस्य नाम किम् आसीत्, साण्डिल्यगोत्रीय आसीत् सः, त्रिविक्रमभट्टस्य पितुः नाम किम् आसीत्, त्रिविक्रमभट्टस्य पितुः नाम आसीत् नेमादित्यः इति, तस्य अपर अपि एकं नाम अस्ति देवादित्य इति नाम्नापि सः अपि प्रसिद्धः भवति एव। त्रिविक्रमस्य कृते चम्पूकाव्ये तस्य विषये प्रमाणानि प्राप्यन्ते एव। इत्युक्ते कुत्र एतेषु विषयेषु उल्लिखितः अस्ति इत्युक्ते भवन्तः एते विषयः कुत्र द्रष्टुं शक्नुवन्ति, नाम त्रिविक्रमभट्टस्य कृतिमध्ये एव, चम्पूकाव्येषु एव एतद् भवन्तः द्रष्टुं शक्नुवन्ति एव। केचन विषयाः पुनरेकवारं स्पष्टं करोमि, अत्र ये मुख्य मुख्य अंशाः सन्ति, यथा त्रिविक्रमभट्टस्य जन्म अर्थात् गोत्र तस्य भवति साण्डिल्यगोत्रः, परवर्तिसमये वदति त्रिविक्रमस्य पितुः नाम भवति नैमादत्तः इति, पुनश्च अग्रे अपि वदति त्रिविक्रमस्य एतेषु विषयेषु कुत्र उपलभ्यते इत्युक्ते चम्पूकाव्येषु एव एतेषु विषयेषु प्रमाणानि सन्ति एव। अग्रे गच्छामः, सामान्यरूपेण नलचम्पू विषये पश्यामः, अनन्तरं त्रिविक्रमस्य अपि जन्मवृत्तान्तमपि सामान्यरूपेण जानीमः, पुनश्च ये प्रश्नाः सन्ति नाम महत्त्वपूर्णप्रश्नाः सन्ति तान् अपि जानीमः एव। नलचम्पू पश्यन्तु, नलचम्पू दमयन्ती कथा नाम्नि अपि प्रख्यात अस्ति, एतत् स्मरणे स्थापयन्तु। नलचम्पूः अपि अन्यनाम अपि भवति दमयन्ती कथा इति। त्रिविक्रमभट्टः त्रिविक्रमः सभङ्गश्लेषात्मकशैल्या महाभारतं वनपर्वाणि उल्लिखितस्य नलदमयन्त आख्यानम् एव चम्पूकाव्यत्वेन एव उपस्थापयति। अत्र वयं द्रष्टुमपि शक्नुमः किम् एव, त्रिविक्रमभट्टः सभङ्गश्लेषद्वारा महाभारतस्य वनपर्वात् एव किं विषयं स्वीकरोति, नलदमयन्ति कथां तं विषयमेव अत्र किं करोति उपस्थापयति एव। अस्तु, कदाचित् प्रश्नः आगच्छति एव, नलचम्पू कुतः गृहीतम् अस्ति अथवा एतस्य उपजीव्यं काव्यं किं, नलचम्पूः उपजीव्यं काव्यं भवति एव महाभारतस्य
वनपर्वम् इति तत्र भवन्तः उल्लेखं कर्तुम् अपि अर्हन्ति एव अतः एतदपि स्मरणे स्थापयन्तु महाभारतस्य वनपर्वम् इति नलचम्पूसाहित्यिकदृष्ट्या सर्व उत्तमरचना तु अस्ति एव तेन सह कथानकम् अपि अत्यन्तलोकप्रियं वर्तते तत्रापि वदति नलचम्पूसाहित्यिकदृष्ट्या अपि उत्तमा अस्ति अत्र संशयः नास्ति पुनश्च तेन सह किं भवति एतस्य कथा अपि अत्यन्तप्रसिद्धम् अपि भवति एव विषय यदा एकः पठितुम् आरब्धं करोति तदा सः अग्रे पठित्वा गच्छति यतोहि तत्र कथा तादृशी एव कथाः सन्ति यद् बहु रोचकरं भवति एव एतत् ज्ञातवन्तः नलचम्पूविषये अग्रे मदालसचम्पूकाव्यविषये चर्चां कुर्मः एव मदालसचम्पूकाव्यं यदि पश्यामः चेत् एक एषः किं भवति प्रणयगाथा भवति इतः स्मरणे स्थापयन्तु मदालसचम्पू किम् अस्ति एकं प्रणयगाथा भवति एव गाथया नायकः अस्ति कः कुबलयः पुनश्च तत्र नायिका भवति मदालस मदालसयः नाम्ना एव एतद् भवति अतः किं भवति तद् तस्य नाम्ना एव भवति अतः तत् किं भवति तत्र नायिका एव सा भवति अग्रे पश्यामः मार्क एतद् कुतः गृहीतमस्ति इति कदाचिदपि प्रश्नोपि आगच्छति एव प्रश्नोपि एतदपि कदाचित् भवति यत् मदालसचम्पू कुतः गृहीतम् अस्ति अथवा मदालसचम्पू काव्यस्य किं मदालसचम्पूकाव्यं किम् अस्ति उपजीव्यं काव्यं किम् अस्ति इति तत्र भवन्तः वक्तुम् अर्हन्ति मार्कण्डेयपुराणस्य अष्टादश अध्यायात् एकविंशति अध्यायपर्यन्तं तयोः प्रणयलीलायाः वर्णिता अस्ति यदि भवन्तः पश्यन्ति तत्र किं भवति मदालसचम्पू यदस्ति तत्र मार्कण्डेयपुराणस्य अष्टादशतः एकविंशतिपर्यन्तं किं कुबलय पुनश्च मदालस एतयोः विषये तत्र वर्णितम् अस्ति इति दर्शयति एव मदालयस्य चम्पूः मुख्यपटकथाविषयः कुबलयस्य चरित्रं पातालकेतुः वधं मदालसय परिणयः मदालसय वियोगः कुबलयस्य नागराजस्य गृहगमनं मदालसय पुनः प्राप्तिः च एतेषु विषयेषु वर्णितम् अस्ति एव यथा त्रिविक्रमभट्टे क्षम्यताम् नलचम्पू मध्ये किं दृष्टवन्तः नल पुनश्च दमयन्ति एतयोः विषये यथा वर्णितम् अस्ति तथैव अत्रापि भवन्तः द्रष्टुम् अर्हन्ति किं भवति मदालसचम्पू मध्ये मुख्यकथा यदस्ति तद् मुख्यकथां किं भवति तत्र किं विषयकुबलः कुब अत्र यः नायकः अस्ति कुबलस्य चरित्रमस्ति पुनश्च पातालकेतु यत्र तः शक्नोति तस्य वधविषये वर्णितमस्ति पुनश्च अनन्तरं मदालयः सहित तस्य परिणय इत्युक्ते विवाहविषये वर्णितमस्ति मदालय अन्यत्र गच्छति तदपि अत्र वर्णितमस्ति एवं प्रकारेण किं भवति अन्ते पुनश्च तस्य प्राप्ति एवं प्रकारेण मदालसचम्पू मध्ये वर्णितम् अस्ति एव एतत् सामान्यरूपेण तद् तस्य जन्मवृत्तान्तं सामान्यरूपेण भवन्तः द्रष्टुम् अर्हन्ति एतत् किंवदन्ती अस्ति कथितमस्ति यत् प्रारम्भिकसमये किं भवति यद् त्रिविक्रमभट्टस्य पिता अस्ति नैमादित्यः सः अत्यन्तं विद्वान् आसीत् राज्यस्य राजसभायां मुख्यपण्डितः अपि आसीत् एकस्मिन् दिवसे किं भवति तस्य एकः पुत्रः भवति यस्य नाम अस्ति त्रिविक्रमभट्टः इति किन्तु त्रिविक्रमभट्टः किं भवति तथा ज्ञानी नास्ति सः अत्यन्तं जडबुद्धियुक्तः अस्ति महामूर्खः आसीत् परवर्तिसमये किं भवति नैमादित्ये कदाचित् कार्यार्थं सः न समीपस्थं ग्रामं प्रति गच्छति तस्मिन् एव काले राज्यस्य यः विद्वत् सभायाम् एकः पण्डितः आगच्छति सः किं करोति मुख्यपण्डितेन अथवा राजपण्डितेन सह शास्त्रार्थं कर्तुं स इच्छति किन्तु भवति किमत्र पण्डितः अनुपस्थितः आसीत् अतः राजा किं करोति त्रिविक्रमम् एव आह्वयति तस्मिन् समये त्रिविक्रमभट्टः किं करोति तस्य कुलदेवी आसीत् सरस्वती तस्य स्तुतिं करोति तस्मिन् समये तस्य स्तुत्याः सन्तुष्टः भूत्वा सरस्वतीदेवी किं करोति तं वदति यावत्पर्यन्तं तस्य भवतः पिता नागच्छति तावत्पर्यन्तम् अहं भवतः कण्ठे भविष्यामि इति अनन्तरं सरस्वतीदेवी आशीर्वादं त्रिविक्रमशास्त्रार्थ विजयः भवति स राज्ञपुरस्कारमपि प्राप्तं गृहं प्रति आगच्छति तस्मिन् समये सः किं करोति नलचम्पूकाव्यं रचनां करोति किन्तु परन्तु अपरं किं भवति तस्य पिता अपि राज्यं समागच्छति तस्मिन् समये किं भवति सः नलचम्पूकाव्य सप्त उल्लासानपि रचनां करोति परवर्तिसमये यदा पिता आगच्छति सरस्वती गच्छति एवं प्रकारेण किं भवति नलचम्पू मध्ये सप्त उल्लासपर्यन्तमेव रचना भवति अतः एतद् भवति नलचम्पूः एव अतः त्रिविक्रमस्य एव कथं स ज्ञानं प्राप्तवान् तस्य एव वृत्तिः भवति एव इदानीं तस्य त्रिविक्रमभट्ट पुनश्च नलचम्पू सम्बन्धित केचन प्रश्नास्ति तान् समालोचनां कुर्मः एव एतस्य यत् पी डी एफ़् अस्ति त
तद्भवन्तः द्रष्टुम् अर्हन्ति अहं शीघ्रातिशीघ्रम् एतस्य लिङ्क् समूहे प्रेषयिष्यामि एव पश्यन्तु प्रथमे अस्ति एव त्रिविक्रमभट्टस्य रचयिता त्रिविक्रमभट्ट देशरचयिता आसीत् गीतिकाव्यस्य पद्यकाव्यस्य गद्यकाव्यस्य चम्पूकाव्यस्य अत्र गद्यस्थने पद्य अभवत् एव अस्तु विकल्प सम्यक् अस्ति एव तदेव पर्याप्तम् अस्ति त्रिविक्रमभट्ट डेस् रचयिता आसीत् उत्तरं वदामः ये केऽपि अत्र चतुर्दशजनाः द्वादशजनाः उपस्थिताः सन्ति अत्र सम्यक् उत्तरं किं भवति वदामः एव सम्यक् दीप्तिरेखा भगिनी त्रिविक्रमभट्ट कस्य रचयिता आसीत् इत्युक्ते त्रिविक्रमभट्ट चम्पूकाव्यस्य एव रचयिता भवति एव काव्यं द्विविधम् अस्ति वयं जानीमः एकमस्ति दृश्यं श्रव्यं दृश्यम् इत्युक्ते भवति किं तत्र हाँ मातालसचम्पू नवसारितलेखा अस्तु अत्र किं वदति त्रिविक्रमभट्ट किं करोति तत्र क्षम्यतां काव्यं द्विविधम् अस्ति अस्माकम् एकं किं भवति अस्माकं दृश्यम् अपरमेकम् अस्ति श्रव्यं दृश्यमध्ये नाटक इत्यादि दशः आगच्छन्ति श्रव्य अस्माकं गद्यपद्ये चम्पू आगच्छति अतः चम्पूकाव्यस्य प्रथमकविः भवति एव त्रिविक्रमभट्ट एव अस्तु परवर्ती प्रश्नं प्रति गच्छामः सम्यक् एव ये केऽपि पश्यन्ति तेषां कृते धन्यवादः उत्तराणि अपि लिखन्तु चम्पू इति काव्यं केन विरचितं संशयः नास्ति एव चम्पू काव्यस्य रचनाकारः कः अस्ति चम्पूकाव्यस्य रचनाकारः भवति एव त्रिविक्रमभट्ट अत्र सन्देहः अपि न भवेत् एव यथा अन्य बिन्दवः सन्ति विकल्पाः सन्ति जयदेवस्य कृतिविषये यदि वयं पश्यामः जयदेव हा डि इति विकल्पः अत्र उपरि अस्ति अतः परन्तु सम्यक् रूपेण डि इति एव लिखन्तु जयदेवस्य कृतिः अस्ति अस्मि वयं जानीमः तद् गीतगोविन्द इति भवति तत्रापि तदेव एकं पर्याप्तम् अस्ति पुनश्च भवभूतीनामपि कृतित्रयं पुनश्च भोजराजस्यपि तथैव कृते भवन्ति कदाचित् पुनः तेषु विषयेषु चर्चां कुर्मः एव अस्तु मदालसचम्पूकाव्यं केन विरचितम् अत्यन्तसरलप्रश्नः एव अस्ति मदालसचम्पूकाव्यं केन विरचितम् इति भवभूति भोजराज बाणभट्ट त्रिविक्रमभट्ट वदामः अत्र सम्यक् विकल्पः किं भवति मदालसचम्पूकाव्यस्य रचनाकारः सम्यक् एव अत्र मदालसचम्पूकाव्यस्य रचनाकारः भवति एव त्रिविक्रमभट्ट इति अस्तु परवर्ती यथा सन्ति अत्र भवन्तः उत्तराणि वदन्तु भवभूतेः कृति किं किम् अस्ति इति भवभूतेः किं किं कृति अस्ति भवन्तः अत्र वक्तुमपि अर्हन्ति एव भवते कति कृतयः सन्ति तेषां कृतीनां नामानि एव शीघ्रं शीघ्रं किञ्चित् वदामः इति अहं चिन्तयामि भवभूतिविषये एव प्रायः अस्माकं चर्चा पूर्वमपि अभवत् इति अतः भवन्तः अपि अत्रापि वक्तुम् अर्हन्ति एव भवभूते कानि कानि कृतयः सन्ति सम्यक् एव भवभूते कृतित्रयं भवति प्रारम्भिकसमये किम् अस्ति तत्र महावीरचरितम् उत्तररामचरितं मालतिमाधवम् एवं प्रकारेण भवभूते कृतित्रयं भवति एव तथैव भोजराजस्य विषये सामान्यरूपेण इदानीं वदामः भोजराजस्य कानि कानि कृतयः सन्ति अथवा तस्य का कृतिः अस्ति भोजराजस्य कृतीनां विषये सामान्यरूपेण चर्चां कुर्मः एव शीघ्रं शीघ्रं वदामः भोजराजविषये ये सन्ति तेषां कृते सम्यक् एव मालतिमाधवं महावीरचरितं तत्तु सम्यक् अस्ति एव इदानीं भोजराजस्य विषये चलति एव भोजराजस्य विषये वदामः भोजराजस्य कृतीनां विषये एव चर्चां कुर्मः एव वयं जानीमः अत्र सन्देहः नास्ति भोजराजः कश्चन महान् नाम तद् किं राजा आसीत् एव शीघ्रं शीघ्रं वदामः नास्ति सन्देहः अत्र तस्य बहूनि नाम बहव्य कृतयः सन्ति तथापि तेषु यदि वयं पश्यामः चेत् काश्चन तद् प्रमुखः कृतयः सन्ति यथा तत्र सरस्वतीकण्ठाभरणम् इति सरस्वतीकण्ठाभरणं शृङ्गारप्रकाशः इति तत्त्वप्रकाशः एवं प्रकारेण तस्य प्रायः सप्त अष्ट कृतयः सन्ति एव अस्तु एव बाणभट्टस्य अपि कृतीनां विषये वदामः बाणभट्टस्य कति कृतयः आसन् इति शीघ्रं शीघ्रम् अस्तु यावद्भवन्ति तावत् परं प्रश्नं पश्यामः एव परवर्तिप्रश्नः अस्ति नलचम्पूकाव्ये कति उच्छवासः सन्ति नलचम्पूकाव्ये हा निश्चय सूक्तीनां विषये अपि आनयामः एव किञ्चित् एते यथा नलचम्पू त्रिविक्रमभट्ट अस्ति परवर्तिसमये त्रिविक्रमभट्टात् परं पुनश्च अग्रे श्रीहर्ष एतेषु विषयेषु चर्चा समाप्ते परमेव अग्रे निश्चयेन किं भविष्यति सूक्तीनां विषये वैदिकसूक्तीनां विषये चर्चां कुर्मः एव नलचम्पूकाव्ये कति
उच्छवास सन्ति पञ्च सप्त षड् अष्ट सम्यक् एव अत्र विकल्प सप्तम एव सी विकल्प एव सम्यक् भवति सप्त उच्छवास सन्ति इति परवर्ती प्रश्न अस्ति पश्यन्तु नलचम्पू काव्यं कस्यः कथायाः आधारितम् अस्ति नलचम्पू काव्यं कस्यः कथायाः आधारितम् अस्ति महाभारत वैदिक रामायण काल्पनिक पश्यामः चेत् तत्र सम्यक् विकल्पः किम् अस्ति शीघ्रं वदामः नलचम्पू काव्यं कस्यः कथायाः आधारितम् अस्ति सम्यक् विकल्पः एव ये खलु ए इति वदन्ति अत्र महाभारतकथायाः एव अत्र किं भवति अंश एव भवति एव किमस्ति कादम्बरी हा सम्यक् वानभट्ट हर्षचरितं कादम्बरी चण्डीशतकं सम्यक् गायत्रीजी तस्य कृतित्रयमस्ति एव हर्षचरितं पुनश्च कादम्बरी द्वितीयं भवति चण्डीशतकम् इति सम्यक् महाभारतस्य कुतः उद्धृतमस्ति कस्मात् पर्वतः उद्धृतमस्ति एकवारं तदपि वदामः चेत् उत्तमं भवति नलचम्पू काव्यं महाभारतात् तु गृहीतमस्ति किन्तु महाभारत कुतः गृहीतमस्ति तदपि वदन्ति चेत् इतोपि सम्यक् भवति सम्यक् एव ए विकल्प सम्यक् अस्ति एव वनपर्वात् एव वनपर्वत एव गृहीतं भवति परवर्ती अस्ति नवसारी शिलालेखनम् इति केन विरचितं परवर्ती अस्ति नवसारी लेखम् इति केन विरचितं भट्टिना वाणभट्टेन त्रिविक्रमभट्टेन अथवा कालिदासेन शीघ्रं वदामः अत्र सम्यक् विकल्पः किं भवति इति सम्यक् एव त्रिविक्रमभट्टद्वारा एव विरचितमेव भवति नवसारी शिलालेखनम् इति तस्यैव कृति भवति बाणभट्टस्य तु विषये चर्चा जाता एव बाणभट्टस्य कृतित्रयं भवति भट्टिविषये तु भवन्तः जानन्ति एव कालिदासस्य सप्तकृतयः सन्ति अतः सम्यक् विकल्पः अत्र किं भवति त्रिविक्रमभट्टस्य एव कृति इति सम्यक् एव वनपर्व इति सम्यक् एव सिंहादित्य इति नाम्ना कः प्रसिद्धः अस्ति परवर्ती प्रश्नः अस्ति सिंहादित्य नाम्ना कः प्रसिद्धः आसीत् इति त्रिविक्रमभट्ट श्रीहर्षः कालिदासः भासः शीघ्रं शीघ्रं किञ्चित् वदामः एव त्रिविक्रमभट्ट सिंहादित्य इति नाम्ना कः प्रसिद्धः आसीत् सम्यक् एव त्रिविक्रमभट्ट एव प्रसिद्धिः आसीत् त्रिविक्रमभट्टे प्रसिद्धः आसीत् एव परवर्ती प्रश्न अस्ति पश्यन्तु त्रिविक्रमभट्टः अस्य कस्मिन् काव्ये श्लेष अलङ्कारस्य सृष्टु प्रयोगः लभ्यते त्रिविक्रमभट्टस्य कस्मिन् काव्ये श्लेष अलङ्कारस्य सम्यक् रूपेण प्रयोगः दृश्यते नलचम्पु नवसारि शिलालेखं मदालसा चम्पूकाव्यम् अथवा कोऽपि नास्ति पश्यमत्र सम्यक् विकल्पः किं भवति त्रिविक्रमभट्टस्य कस्मिन् काव्ये श्लेष अलङ्कारस्य सृष्टु प्रयोगः लभ्यते नलचम्पु नवसारि शिलालेखं मदालस चम्पूकाव्यम् अथवा कोऽपि नास्ति एवं चत्वारि विकल्पाः सन्ति वदामः अत्र सम्यक् विकल्पः किं भवति इति सम्यक् एव त्रिविक्रमभट्टस्य कस्मिन् काव्ये इत्युक्ते नलचम्पू मध्ये एव श्लेषालङ्कारस्य अधिकाधिकप्रयोगः दृश्यते एव नलचम्पूकाव्यस्य नायिका अस्ति जानीमः नलचम्पूकाव्यस्य नायिका का अस्ति दमयन्ती इन्दुमती शकुन्तला इरावती नलचम्पूकाव्यस्य नायिका अस्ति अत्र सन्देहः नास्ति दमयन्ती भवति नल दमयन्ती एतयोः वार्ता तत्र वर्णितमस्ति किल अतः सम्यक् विकल्पः अत्र किं भवति नलचम्पूकाव्यस्य नायिका अस्ति दमयन्ती परवर्ती प्रश्नः अस्ति त्रिविक्रमभट्टस्य जन्म कस्मिन् गोत्रे अभवत् अहं पूर्वमेव पृष्ट उक्तवान् एव तस्य गोत्रम् इत्यादि किञ्चित् स्मरणे स्थापयन्तु इति त्रिविक्रमभट्टस्य जन्म कस्मिन् गोत्रे अभवत् पश्यामः चेत् अत्र त्रिविक्रमभट्टस्य गोत्रः आसीत् साण्डिल्यगोत्रः साण्डिल्यगोत्रे एव तस्य जन्म एव अभवत् एव परवर्ती प्रश्नं पश्यामः एकादशप्रश्नः नलचम्पूकाव्यस्य टीकाकारः अस्ति नलचम्पूकाव्यस्य एतेषु कः टीकाकारः भवति चन्द्रपालः राजपालः अथवा धर्मपालः अथवा चन्द्रपालः वदामः अत्र सम्यक् विकल्पः किं भवति अत्र वास्तविकरूपेण चन्द्रपाल इति वारद्वयं लिखितम् अस्ति प्रथमे अस्ति पुनश्च चतुर्थे अपि अस्ति चन्द्रपाल इति अस्तु नलचम्पूकाव्यस्य टीकाकारः कः भवति इत्युक्ते अत्र विकल्पद्वयं चन्द्रपाल अथवा ए अथवा डि उभयमेव शुद्धं भवति परवर्ती प्रश्नः अस्ति नलचम्पूकाव्यस्य अन्यनाम अस्ति नलचम्पूकाव्यस्य अन्यनाम अथवा अपरनाम किं भवति अहमपि एतत् प्रारम्भिकसमये उक्तवान् एव नलचम्पूकाव्यस्य अपरनाम किम् अस्ति सम्यक् अस्ति एव एतस्य नाम अन्यनाम भवति दमयन्तीकथा सम्यक् एव यतोहि नल अस्ति इति बहवः नलकथा इति चिन्तयति किन्तु एतत् किम् अशुद्धं भवति अत्र किं भवति नलचम्पूकाव्यस्य अन्यनाम अस्ति दमयन्तीकथा इति नलचम्पू विभक्तं कृतम् अध्यायेषु उच्छवासेषु अङ्केषु सर्गेषु
नलचम्पू विभक्तम केन भवति इत्युक्ते उच्छवासेषु विभक्तम अस्ति एव यत्र भवन्तः किं भवन्ति सप्त उच्छवासः सन्ति एतदपि स्मरणे स्थापयितुम् अर्हन्ति अत्र सप्त उच्छवासः सन्ति एव यतोहि एतद् चम्पूकाव्यम् अस्ति एव एतस्मिन् विषये अहं पूर्वमेव उक्तवान् कथं सः किं करोति सप्त उच्छवासेन किमर्थम् अस्ति तदपि अत्र पूर्वमेव स्पष्टं कृतवान् एव परवर्तिप्रश्नः अस्ति चम्पूकाव्यं भवति गद्यं गद्यकाव्यं पद्यकाव्यं गद्यपद्यमिश्रितकाव्यं कोऽपि नास्ति चम्पूकाव्यं किमस्ति अत्र सन्देहः नास्ति एव गद्यं न भवति पद्यमपि न भवति गद्यपद्यमिश्रितमेव चम्पू उच्यते अतः सम्यक् विकल्पः अत्र चम्पूकाव्यम् इति परवर्ती प्रश्न अस्ति चमत्कृत पुनानि सौहृदानि विस्मृतिकृतं प्रसादयति इति चम्पू कः कथयति एतद् चम्पूकाव्यविषये वदति चमत्कृत्य पुनाति सहृदयान् विस्मयीकृतं प्रसादयति इति चम्पू एतद् वाक्यं कस्य अस्ति हरिदासभट्टाचार्य मम्मटाचार्य भामह दण्डी एतेषु कः एतद् वाक्यम् उक्तवान् चम्पूकाव्यविषये इति प्रश्नं करोत्येव चमत्कृत्य पुनाति सहृदानि विस्मीकृतं प्रसादयति इति चम्पुः चम्पू एतत् करोति इति केन उक्तम् इति अत्र प्रश्नं करोति एव हरिदासभट्टाचार्यः अथवा मम्मटाचार्यः अथवा भामः अथवा दण्डी पश्यामः चेत् अत्र सम्यक् विकल्पः भवति भट्टाचार्य एव एतद् वाक्यम् उक्तवान् एव नीलकण्ठविजयचम्पू कस्य क्षम्यतां नीलकण्ठविजयचम्पू कस्य रचना अस्ति त्रिविक्रमभट्ट नीलकण्ठदीक्षितः भामः अथवा दण्डी दण्ड इति वास्तविकरूपेण अत्र टङ्कणदोषात् एव अभवत् एव अत्र प्रश्नं करोति नीलकण्ठविजयचम्पू कस्य रचना अस्ति इति त्रिविक्रमभट्ट नीलकण्ठदीक्षितः अथवा भामः सम्यक् एव एषम् उत्तरम् अत्र किम् अस्ति नीलकण्ठदीक्षितः इति अस्ति ए विकल्पः तेषामेव सम्यक् अस्ति अस्तु मित्राणि एतदेव अद्यतनसत्रमासीत् यत्र वयं प्रायः किं त्रिविक्रमभट्टसम्पर्के एव पुनश्च तस्य कृतीनां विषये सामान्यरूपेण चर्चां कृतवन्तः अग्रे इतोपि वयं चर्चां कुर्मः अन्यसंस्कृतसाहित्यकवीनां विषये तावत्पर्यन्तं विरमामि जेतु भारतं वदतु संस्कृतं वन्दे मातरं अद्य रात्रौ संस्कृतनियुक्तिसम्पर्के सूचनाविषये पुनः आलोचनां कुर्मः पुनः लैव् भवामः धन्यवादः शुभरात्रिः